बदरीक्षेत्रं गत्वा तत्र ब्रह्मविद्भिः साकं बहुधा ब्रह्मविचारं कृत्वा प्रस्थानत्रयमिति प्रथितानां भगवद्गीता दशोपनिषत् ब्रह्मसूत्राणाम् अद्वैतसिद्धान्तस्फोरकाणि निखिलसुधीजनाभिष्टुतानि अनवद्यानि भाष्याणि व्यररचन्। तद्वत् उपदेशसाहस्री विवेकचूडामण्यादीन् नैकान् प्रकरणग्रन्थान् उपनिबबन्धुः तथा गणेशपञ्चरत्न सौन्दर्यलहरी शिवानन्दलहर्यादीनि नैकानि रमणीयानि स्तोत्राणि उपन्यभांसुः। ततः त्रिः समग्रे भारते देशे सञ्चारं विधाय वेदविरुद्ध मतावलम्बिनो जनान् वादे व्यजेषत। सनातन वैदिकधर्मम् औपनिषदम् अद्वैतसिद्धान्तञ्च सर्वत्र प्राचारयन् काश्मीरदेशे सर्वज्ञपीठम् अध्यरुक्षन् सनातन वैदिकधर्मस्य सार्वदिकप्रचाराय